मंद विष सर्प कथा। पुरातन काले कश्चन ग्रामः आसीत्। ग्रामे एकं जीर्णम् उद्यानम् आसीत्। तत्र कश्चन सर्पः वासं करोति। सर्पस्य नाम आसीत् मन्दविषः। गच्छता कालेन मन्दविषः वृद्धः जातः। तस्य शरीरे शक्तिः न्यूना जाता। इदानीं सः पूर्ववत् वेगेन चलितुं न शक्नोति। स्वकीयम् आहारं संग्रहीतुमपि न शक्नोति। कथमपि कष्टेन सह जीवति। कदाचित् मन्दविषः सरोवरस्य तीरे मौनं स्थितः आसीत्। सः किञ्चिदपि न चलति। तपस्वीव निश्चलं स्थितः आसीत्। तदा कश्चन मण्डूकः तत्र आगतवान्। सः मण्डूकः दूरतः एव सर्पं दृष्ट्वा चिन्तितवान्। अहो, कथम् एषः सर्पः किञ्चिदपि न चलति? दर्शनेन ज्ञायते यत् सः जीवति, परन्तु किमर्थं सः न चलति? भवतु, तमेव पृच्छामि। इति निर्णयं कृत्वा सः दूरे एव स्थित्वा सर्पं पृष्टवान्। भोः सर्प, किमर्थम् एवम् उपविष्टवान् अस्ति? इति सर्पः किमपि उत्तरं न उक्तवान्। मण्डूकः पुनरपि पृष्टवान्। भोः, किमर्थं भवान् आहारान्वेषणं न करोति? इति इदानीं सर्पः किञ्चित् चलितवान्, उक्तवान् च, गच्छतु भोः, मन्दभाग्यस्य मम वृत्तान्तश्रवणेन भवतः किं प्रयोजनम्? गच्छतु भवान्, गच्छतु भवान्। इति मण्डूकस्य कुतूहलम् अधिकं जातम्। सः पुनः पृष्टवान्, मम भवतः वृत्तान्तं मामपि वदतु, तेन भवतः दुःखमपि न्यूनं भवति। इति सर्पः इदानीमपि वक्तुं निराकृतवान्। मण्डूकः पुनः पुनः अनुरोधं कृतवान्। अन्ते सर्पः उक्तवान्, पूर्वम् अहं ब्रह्मपुरे वासं कृतवान्। तत्र कश्चन ब्राह्मणः वासं करोति स्म। तस्य नाम कौण्डिन्यः। कौण्डिन्यस्य एकः एव पुत्रः आसीत्। सः पुत्रः सुन्दरः, विद्यावान्, सर्वगुणसम्पन्नः च। यदा सः विंशतिवर्षीयः आसीत् तदा दुष्टस्वभावः अहं तं दष्टवान्। अनुक्षणं सः मृतः एव। मृतं पुत्रं दृष्ट्वा कौण्डिन्यः अतीव दुःखितः। तस्य बान्धवाः सर्वे अपि तत्र आगताः। ते सर्वे कौण्डिन्यं सान्त्वनवचनानि उक्तवन्तः। परन्तु कौण्डिन्यस्य दुःखं न शान्तम्। अन्ते सः कोपेन मां शप्तवान्, भोः दुष्टसर्प, भवान् निरपराधिनं मम पुत्रं विनाकारणं दष्टवान् अस्ति। अतः अद्य आरभ्य भवान् मण्डूकानां वाहनं भविष्यति। इति अनन्तरञ्च शोकार्तः सः अरण्यं गतवान्। अहं तु तस्य शापवचनात् मण्डूकानां वाहनरूपेण सेवां कर्तुम् अत्र आगतवानस्मि। इति सर्पस्य वचनानि श्रुत्वा सः मण्डूकः अतीव सन्तुष्टः। सः शीघ्रमेव ततः गत्वा मण्डूकराजं जालपादम् उक्तवान्, महाराज, कश्चन शापग्रस्तः सर्पः अत्र आगतः अस्ति। सः मण्डूकान् न खादति, अपि तु अस्माकं वाहनरूपेण सेवां करिष्यति। इति मण्डूकराजः जालपादः, एवं वा, दर्शयतु तं सर्पम्। इत्युक्त्वा मण्डूकेन सह सरोवरस्य तीरम् आगतवान्। मण्डूकराजं दृष्ट्वा मन्दविषः विनयेन, महाराज, मम पृष्ठम् आरोहतु भवान्। इति उक्तवान्। मण्डूकराजः
आनंदेन सर्पस्य पृष्ठम् आरुह्य उपविष्टवान्। अन्ये अपि मण्डूकाः अहमहमिकया सर्पस्य पृष्ठम् आरूढवन्तः। अनन्तरं सर्पः शीघ्रम् इतस्ततः सञ्चारं कृतवान्। सर्वे अपि मण्डूकाः अत्यन्तं सन्तुष्टाः। अनन्तरदिने अपि सर्वे मण्डूकाः सर्पस्य पृष्ठम् आरूढवन्तः। सर्पः चलितुम् आरब्धवान्, परन्तु अद्य सः मन्दं चलति। तदा मण्डूकराजः तं पृष्टवान्, भोः सर्प, अद्य किमर्थं शीघ्रं न चलति भवान् इति। सर्पः उक्तवान्, किं करोमि महाराज, आहारं विना मम शरीरे शक्तिः एव नास्ति, कथं शीघ्रं चलामि इति। मण्डूकराजः, एवं वा, तर्हि भवान् एतेषु एकं मण्डूकं खादतु, मम अनुमतिः अस्ति इति उक्तवान् सर्पः। यथा महाराजः आज्ञापयति इति उक्त्वा एकं मण्डूकं खादितवान्। अनन्तरं सः प्रतिदिनमपि एकैकं मण्डूकं महाराजस्य अनुमत्या खादति। महाराजस्य अनुपस्थितौ अन्यानपि मण्डूकान् खादति। अल्पेन एव कालेन मण्डूकराजं जालपादं विहाय अन्यान् सर्वानपि मण्डूकान् सः खादितवान्। अन्ते तु मण्डूकराजमपि खादितवान्। स्कन्धेनापि वहेच्छत्रून् कार्यमासाद्य बुद्धिमान्, यथा वृद्धेन सर्पेण मण्डूका विनिपातिताः।